ओम ओम विष्णु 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 हरि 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 ओम नमः परमात्मने श्री पुराण पुरुषोत्तमस्य विष्णुराज्ञा प्रवर्तमानस्य अध्या श्री ब्रह्मणो द्वितीय प्रार्थे श्री श्वेतवाराह कल्पे देवस्वतमन्वन्तरे अष्टाविंशत्तमे कलिगे कलिप्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गते पुण्यक्षेत्रे ऋषिकेशक्षेत्रे तपोवने आनन्दधामे आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे आषाढमासे कृष्णपक्षे चतुर्थ्यां तिथौ अद्य भौमारुपलक्ष्यते अमुक योगे अमुक करणे अमुक राशिस्थिते श्री सूर्ये अमुक राशिस्थिते चन्द्र भौम बुध गुरु शुक्र शनि एवं ग्रह विशेष विशिष्टायां सुपुण्यतो मम यजमानः स्वस्थ श्रीमान श्री बंसल गोत्रोत्पन्ना श्री केशव गाड़िया झुंझुनू निवासिनः जन्मदिवसस्य शुभ अवसरे आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं तथा च सर्वमङ्गल कामना हेतवे आदौ गुरुपूजनं तदनन्तरं भगवान् आनन्देश्वर शिवलिङ्गोपरि रुद्राभिषेक कर्मणि तदनन्तर गोपूजन संकल्पं च अहं करिष्ये। ॐ जाग्रतो दूरमुदेति देवं तदुषुतश्च तथैवेति दूरङ्गमं ज्योतिकहं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमत्सङ्कल्प सिद्धिरस्तु। विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। ॐ हरिः ॐ ॐ पयः पृथिव्यां पयो खदिगुपयो दिव्यन्तरिक्षे पयोधाः पयसतिः प्रतिसः सन्तु मह्यम्। ॐ भूर्भुवस्सुः श्री भगवती साम सदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्तिः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं दधिस्नानम्। ॐ दधिक्रावणोऽकारिकं जिष्णुरसशवाजिनः सुरभिनो मुखाकृतवृणाय गुङ्खिदारिखत। ॐ भूर्भुवस्सुः श्री भगवती साम सदाशिवाय नमः। दधिस्नानान्तिः पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं घृतस्नानम्। ॐ घृतं मिमिक्षे घृतमस्य योनिघृतेषु घृतमशधामानुखतमावह मादसु स्वाहा घृतं पृखवक्षि हव्यं मा। ॐ भूर्भुवस्सुः श्री भगवती साम सदाशिवाय नमः। घृतस्नानान्तिः पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं मधुस्नानम्। ॐ मधुवातारिताति मधुक्षरन्ति सिन्धवः माध्वीन्नः सन्तो खदिः मधुनक्तमुतोससो मधुमतपार्थिवगुं रजः मधुद्योरस्तु नः पिता मधुर्मा वनस्पति सूर्यः अस्तु मा दुर्गौ भवन्तु। पुनः श्री भगवते साम सदाशिवाय नमः। स्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं शर्करास्नानम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ भूर्भुवस्सुः श्री भगवते श्याम सदाशिवाय नमः। शर्करास्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं पञ्चामृतस्नानम्। ॐ पञ्चनद्यः सरस्वतीमभियन्ति सस्रोतसा सरस्वती तु पञ्चदः सोदेशे भवत्सरिता। ॐ भूर्भुवस्सुः श्री भगवते साम सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गेस्य मुनिसेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवस्सुः श्री भगवते साम सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। ॐ नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च शिवाय च शिवतराय च श्रीश्याम सदाशिवार्पणमस्तु। ॐ केशवाय नमः, नारायणाय नमः, माधवाय नमः, ॐ गोविन्दाय नमः। प्रक्षालनं हरिः ओं। ॐ गुरुर्ब्रह्मः गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। भगवान् सद्गुरुदेवाय नमो नमः। ध्याये ध्यानं समर्पयामि। पाद्यादिष्टं पूज्य सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि। चन्दनं विलेपयामि। त्वां गन्धर्वाकरस्त्वां इन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् क्षमासमुच्युतः। ॐ भूर्भुवस्सुः परब्रह्मस्वरूपिणी भगवान श्री सद्गुरुदेवाय नमो नमः। चन्दनान्ते अक्षतां समर्पयामि। अक्षतान्ते चरणकमलयो पुष्पाणि समर्पयामि। हरिः ओं। धूपं स्थापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं नैवेद्यं निवेदयामि। ॐ नाभ्यासीदन्तरिक्षगुं शेष्णोद्योः समवर्तता प्रतिहा भूमिशास्त्रोत्रा तथा लोकान् कल्पयन्नः। नैवेद्यान्ते आत्मनीयं जलं तदनन्तरम् आरात्यक्यं कार्यतः। ॐ चन्द्रमा मनसो जातसक्षो सूर्यो अजायत श्रोत्रादायुष्य प्राणस्य मुखादग्निरजायत कदलीगर्भिषं भूतं कर्पूरं तु प्रदीपितम् आरात्तिकमहं कुर्वे पश्यमि परतो भवः। ॐ भूर्भुवस्सुः भगवान् सद्गुरुदेवाय नमो नमः। दिव्यारात्तिक्यं समर्पयामि। दिव्यारात्तिक्यान्ते आत्मनन्दनं समर्पयामि। तदनन्तरं प्रार्थनाकारीतः। ॐ हंस हंसाय विद्महे। परमहंसाय धीमहि तन्नो सद्गुरुः प्रचोदयात्। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। तदनन्तरं नमस्करोमि। बोल सद्गुरुदेव भगवान की जय हो। जय हो। ईश्वराय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः। प्रक्षालनं ॐ गावो मे अग्रतः पातु, गावो मे सन्तु पृष्ठतः, गावो मे सर्वथा पातु, गवां मध्ये वसाम्यहं। गोभ्यो नमः। कर्णकमलयो ध्याय ध्यानं समर्पयामि। पाद्यो पाद्यं हस्तयोरर्घ्यं मुखे आत्मीयं सर्वाङ्गे स्नानजलं समर्पयामि। मा गोभ्यो नमो नमः। चन्दनं विदेशयामि। त्वां चन्द्राकरत्वां इन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् यक्षमादमुच्यता। ॐ भूर्भुवस्सः गोभ्यो नमः। चन्दनां ते अक्षतां समर्पयामि। गन्धद्वारां दुरादर्शां चतुष्टां करिष्ये ईश्वरीं सर्वभूतानां तामिहोपौ स्त्रियं मा। चन्दनां ते अक्षतां समर्पयामि। अक्षतां ते चरणकमलयो पुष्पाणि समर्पयामि। गोभ्यो नमः। धूपम् आघ्रापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं नैवेद्यं नैवेद्यान्ते अनन्तरं तदनन्तरम् अखण्डफलं समर्पयामि। ॐ याः फलनीरफला पुष्पाजाः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुं हसः। ॐ भूर्भुवस्सुवः गोभ्यो नमः। अखण्डफलान् समर्पयामि। हस्तप्रक्षालनपूर्वकम् आरातिक्यं कार्येतः। ॐ चन्द्रमाः सूर्योजातः रुद्राद्वायुश्च प्राणस्य मुखात् अग्निर्जाता कदलीकल्विषं कर्पूरं सुप्रदीपितम् आराध्यकम् अहं कुर्वे पश्य मे वरदो भवः। ॐ मङ्गलं भगवान् शम्भुर्मङ्गलं त्रिखवध्वजः मङ्गलं पार्वतीनाथ त्रैलोक्यमङ्गलं कुरु। गोभ्यो नमः। विद्यारातिक्यं समर्पयामि। विद्यारातिक्यं तदनन्तरं गवां दृष्ट्वा नमस्कृत्वा कुर्यात् प्रदक्षिणा। प्रदक्षिणा कृता येन सप्तद्वीपा वसुन्धरा माता सर्वभूतानां गावा सर्वसुखप्रदा बुद्धिमाकाङ्क्षां पूर्णां लक्ष्यं कार्या प्रदक्षिणा। बुद्धियो प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। गुरु गौ माता की जय, सद्गुरुदेव भगवान की जय, गंगे मैया की जय। ॐ नमः पार्वती पतये हर।